ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तथितेषु शैशिकप्रकरणे भवामः। शैशिकप्रकरणस्यास्य अस्माकं क्रमे तत्र 14 पाठः गतपाठः सम्पन्नः। अस्मिन् 14 पाठे सर्वादौ अस्माभिः कालाढ्यम् इति सूत्रे विचारः विहितः। तस्य अवशिष्टानि यानि उदाहरणानि सायं प्रातिकः पौनः पुनिकः इत्यादीनि साधितानि। कविप्रयोगाः केचन दृष्टाः, तेषां साधुत्व असाधुत्वविचारः, साधुत्वासाधुत्वविमर्शः विहितः। ततः तत्र श्राद्धे शरदः इति सूत्रं पठितम्। श्राद्धार्थे गम्यमाने शरद् इति शब्दात् ठञ् प्रत्ययः भवति। शारदिकं श्राद्धम् इति तस्य उदाहरणं साधितम्। ततः विभाषारोगातपयोः इति सूत्रं पठितं। रोगार्थे आतपार्थे तत्र शरत् शब्दात् विभाषा ठञ् प्रत्ययः भवति, पक्षे अण् भवति। अतः शारदिकः शारदो वा रोगः आतपो वा इति उदाहरणद्वयं तत्र साधितम्। ततः निशाप्रदोषाभ्यां च इति सूत्रं पठितम्। तत्र निशा अपि च प्रदोष इति अस्मात् इति आभ्यां कालवाचकाभ्यां शब्दाभ्यां तत्र ठञ् प्रत्ययः विकल्पेन भवति शैषिकः। अतः ठञः पक्षे नैषिकम् अपि च अणः पक्षे नैषम् इति रूपम् अस्माभिः साधितम्। ततः प्रादोषिकं प्रादोषम् इत्यपि रूपं तत्र उदाहरणत्वेन दृष्टम्। ततः श्वसस्तुट्चा इति श्वसशब्दात् ठञ् वा स्यात् इति तत्र तस्य अर्थः अस्माभिः दृष्टः। तत्र अग्रे उक्तं तस्य तुडागमश्च, नाम तस्य तुडागमोऽपि भवति इति। तत्र द्वारादीनां च इत्यनेन इति सप्तमाध्यायस्थं वृद्धिविधायकं नाम वृद्धेः निषेधविधायकम् ऐजागमविधायकं च सूत्रं पठितम्। एतत् सूत्रसाहाय्येनैव श्वस इति शब्दात् ठञ् परतः तत्र श्वस इति शब्दे तत्र वकारात् पूर्वम् औकारस्य आगमः जातः। अपदान्तत्वात् नपदान्त इति सूत्रस्य प्रवृत्तिः न जाता। अतः द्वारादीनां च इति सूत्रारम्भः तत्र सप्तमाध्याये क्रियते। ततः परं तत्र सूत्रं पठितं सन्धिवेलाद्युदुनक्षत्रेभ्यो इति। सन्धिवेलादिगणपठिताः ये शब्दाः ते ऋतुवाचकाः शब्दाः ये ते नक्षत्रवाचकाश्च ये सन्ति शब्दाः तेभ्यः अण् इति प्रत्ययः भवति इति। तत्र तदेव सन्धिवेलादिभ्यः ऋतुभ्यः नक्षत्रेभ्यश्च कालवृत्तिभ्यः अण् स्यात् इति तस्य अर्थः दृष्टः। ततः सन्धिवेलायां भवः सान्धिवेलं ग्रैष्मं तैषम् इत्यादीनि रूपाणि साधितानि। तत्र सन्धिवेलादिगणः अपि पठितः। तत्रैव गणसूत्रमपि पठितं संवत्सरात् फलपर्वणोः इति। नाम संवत्सर इति शब्दात् फलार्थे पर्वार्थे च गम्यमाने तत्र अण् प्रत्ययः भवति। अतः संवत्सरं फलं पर्व वा इति उदाह्रियते। फलार्थः पर्वार्थो वा यत्र नास्ति तत्र तु सांवत्सरिकम् इत्येव। अतः तत्र उक्तं
सांवत्सरिकमन्यत् इति। ततः परम् एतावानेव विषयः गतपाठे पठितः। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः एवमासीत्: तिष्ठे जातः इत्यर्थे शविष्ठा फल्गुनी इति लुग्वक्ष्यते। सन्धिवेलादिगणं पठति सन्धिवेलेत्यादि संवत्सरात् फलपर्वणोरिति गणसूत्रमिदम् एतावत्पर्यन्तं व्याख्यायामपि दृष्टम्। अधुना अग्रे तत्र सूत्रारम्भः नाम अग्रिमः पाठः आरब्धव्यः वर्तते। एवञ्च तद्धितेषु शैक्षिकप्रकरणस्यास्य 15 पाठः अस्माकं क्रमे भवति तत्र आरब्धः। अस्मिन् 15 पाठे सूत्रं पठ्यते सर्वादौ प्रावृष एण्यः इति। एवं किल तत्र सूत्रस्य यानि पदानि सन्ति तेषां विभक्तिपरिचयः ज्ञेयः। प्रावृषः इति पञ्चम्यन्तं पञ्चमी विभक्तेः एकवचनान्तं भवति। एण्यः इति प्रथमान्तं प्रथमाविभक्तेः एकवचनान्तं भवति। द्विपदं सूत्रम् आहत्य 2 पदे अस्मिन् सूत्रे भवतः। ततः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा शेषे इत्यादिकं सर्वं तत्र लभ्यते। कालात् इति अनुवर्तते, कालात् ठञ् इत्यस्मात् ठञ् तु नानुवर्तते। किं कथयति ग्रन्थकारः इति चेत् किमपि न कथयति। व्याख्याता कथयति। किं कथयति? ऋत्वणोपवादः इति। नाम सन्धिवेलाद्युतुनक्षत्रेभ्योऽण इति नाम प्रावृट् अपि काचिद् ऋतुरेव किल, ऋतुविशेषः, वृष्टिकालः, वर्षर्तुः इति वा। अतः तत्र सिन्धुवेलादि इत्यादि सूत्रेण अण् प्राप्तः। तम् अणं प्रबाध्य प्रकृते अयम् एण्य इति प्रत्ययः प्रवर्तते प्रावृष एण्यः इत्यनेन सूत्रेण। अतः तत्र उक्तं ऋत्वणोपवादः इति। सूत्रार्थः तु तत्र इत्थं ज्ञेयः। नाम प्रावृष इति षकारान्तः यः शब्दः वर्तते कालवाचकः, तस्मात् एण्य इति प्रत्ययः भवति। कः प्रत्ययः? एण्य इति अकारान्तः सः प्रत्ययः। मूले उदाहृतं किं? प्रावृषेण्यः इति। तदेव अग्रे अग्रे कथयति। प्रावृषेण्य इति व्याख्यातारं पश्यन्तु। प्रावृड् वर्षर्तुः एवं खलु। तत्र भवादि इत्यर्थः, नाम तत्र भवः, तत्र जातः इति वा अर्थः। अस्मिन् अर्थे प्रावृष इति सप्तम्यन्तात् सुब्लुकि सति सप्तम्यन्तात् एण्य प्रत्ययः सुब्लुकि प्रावृष एण्य मेलनेन प्रावृषेण्य। सुप्रत्ययः सस्यरुत्वे विसर्गे सति प्रावृषेण्यः इति रूपं तत्र भवति सिद्धम्। समीचीनम्। ततः जाते तु ठञ् वक्ष्यते एवं किल। नाम प्रावृषि जातः ठैन ठप् ठप् एवम् एवं ठप् वक्ष्यते। तत्र सूत्रमेव वर्तते एकं प्रावृषष्ठपु इति, तद् अग्रे वक्ष्यते जातार्थे। अतः प्रकृते प्रावृषि भवः इत्येव अर्थः कर्तव्यः। प्रावृषि जातः इति अर्थः न कर्तव्यः। प्रावृषि भवः इत्येव। यथा जातार्थे विशेषेण अग्रे प्रावृषष्ठपु इत्यनेन ठप् अग्रे वक्ष्यते। कथयति प्रक्रियालाघवार्थं णकारोच्चारणम् इति। क्व
एण्य इति प्रत्यये। अन्यथा तत्र यदि ढ प्रत्ययः तस्य स्थाने ए आदेशः इति कृत्वा एय इति प्रावृषढ इति ढ प्रत्ययः यदि कश्चन कृतः अभविष्यत् तस्य एय इति आदेशः पुनः मध्ये कस्यचित् णुतः आगमः वक्तव्यः भवति स्म, तदा एय अनयोः मध्ये णकारः आगत्य तिष्ठति स्म। तत्सर्वम् अकृत्वा साक्षात् णकारसहितम् एण्य इति प्रत्ययं पठति इति भावः। वृथा प्रक्रिया गौरवं न स्यात्, तदपेक्षया अत्रैव तत्र एण्य इति इति नाम साक्षात् एण्य इति प्रत्ययस्य एव विधानं कृत्वा प्रक्रियागतः लाघवः सूत्रकारेण अत्र आचरितः वर्तते। एवं खलु। अग्रे कथयति। एतावानेव विशेषः अस्मिन् सूत्रे वर्तते। अग्रे सूत्रं वर्तते वर्षाभ्यष्ठक् इति। एवं खलु। तर्हि तत्र वर्षाभ्यः इति पञ्चमी विभक्तेः एकवचनान्तं भवति रूपं। समीचीनं। वर्षाशब्दः नित्यबहुवचनान्तः इति कदाचित् भवन्तः जानीयुः। तदेव व्याख्याता अपि कथयिष्यति। ठक् ठक् इति प्रथमान्तम्। एवं खलु। प्रकृतसूत्रं प्रति प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा शेषे कालाट्ठञ् इत्यस्मात् कालात् इति अनुवर्तते। एवं किल। तत्र व्याख्याता कथयति, नाम आदौ तु सूत्रार्थः कर्तव्यः। एवं खलु। नाम वर्षा इति शब्दः यः कालवाचकः, एवं खलु, तस्मात् शैषिके अर्थे ठक् प्रत्ययः भवति इति तत्र उच्यते। व्याख्यातारं पश्यन्तु। तृतीयर्तौ नाम तृतीया या ऋतुः तदर्थे नाम तृतीयर्तौ वर्षाशब्दः नित्यं बहुवचनान्तः। ऋत्वर्थे अयं वर्षाशब्दः नित्यबहुवचनान्तः। तत्रापि तृतीयऋतुः यः तदर्थे। एवं किल। अग्रे कथयति। नाम तत्र कोशप्रामाण्यं यच्छति। अप्सुमनः समासिकता वर्षाणां बहुत्वम् इति। नाम अप् सुमनस् समासिकता समासिकता वर्षा एतेषां बहुत्वं भवति इति लिङ्गानुशासनसूत्रात् इति। नाम लिङ्गानुशासने इदं सूत्रं तत्र पठितं वर्तते, तेन इदं ज्ञायते इति। एवं खलु। अग्रे अमरकोशस्यापि प्रामाण्यं ददाति। स्त्रियां प्रावृट् स्त्रियां भूम्नि वर्षाः इत्यमरः। नाम नित्यबहुवचनान्तः एषः कालवाचकः वर्षा इति शब्दः। कालवाचकत्वं च कुतः इति चेत् तत्र ऋतुवाचकत्वात्। तृतीयर्तौ इति खलु उक्तम्, अतः। अस्तु, अग्रे उच्यते वर्षाशब्दात् जाताद्यर्थे ठगित्यर्थः इति। वर्षा इति शब्दः ततः जाताद्यर्थे। तर्हि कथं विग्रहः कर्तव्यः? वर्षासु साधु वार्षिकं वासः इति। तत्र मूले विग्रहविषये किञ्चित् कश्चन विशेषः उच्यमानः वर्तते। तत्र पश्यन्तु। वर्षासु साध्विति
मूले उच्यते वर्षासु साधु वार्षिकं वासः इति उदाह्रियते। साधु इत्यस्य अर्थं कथयति व्याख्याता हितकारी इति। तर्हि अस्मिन् अर्थे वर्षा इति शब्दात् ठक् प्रत्ययः एतेनैव सूत्रेण किति च इत्यनेन आदिवृद्धिः वार्ष ठ इकादेशः वार्ष इक भत्वात् नैव वार्षा इक भत्वात् वार्षा इत्यत्र अन्त्यस्य आकारस्य लोपः वार्ष इक वार्षिकसु अम्पूर्वरूपादिकं विधाय वार्षिकम् इति सिद्ध्यति। एवं खलु। ततः कथयति व्याख्याता ननु तत्र साधुः इति साधुः इति अधिकारस्य शेषाधिकारबहिर्भूतत्वात् कथं साध्वर्थे अयं प्रत्ययः। एवं खलु। नाम वर्षाभ्यष्ठक इत्यनेन ठक् इति प्रत्ययः तत्र साधुः इत्यस्मिन् अर्थे नाम इति अर्थं पुरस्कृत्य तस्य विग्रहः प्रदर्श्यमानः वर्तते। एवं खलु। वर्षासु साधुः वार्षिकं वासः इत्येवं रूपेण। तर्हि इति साध्वधिकारस्य नाम अयं नाम तत्र साधुः इति अर्थः तु तत्र इति यः अधिकारः नाम तत्र साधुः इति साध्वधिकारः इत्युच्यते। तत्र साधुः इति अस्यापि अधिकारः अस्ति अग्रे, परन्तु सः शेषाधिकारेण अन्तर्भवति। तदेव कथ्यते बहिर्भूतत्वात् कथं साध्वर्थे अयं प्रत्ययः। साध्वर्थे अयं प्रत्ययः कथम् इत्यत आह अत आह किं कालादिति। मूले पश्यन्तु कालात् साधु पुष्प्यत्पच्यमानेषु इति साध्वर्थे इति कथयति अग्रे साध्वर्थ इति साध्वर्थेऽपि ठगित्यर्थः इति। तत्र कालात् इति ग्रहणं कृतमस्ति। अतः वस्तुतः तत्सूत्रं पञ्चमाध्यायस्य तृतीयपादस्य नाम अस्यैव पादस्य तत्र 43 सूत्रं भवति। एवं किल। तत् 43 सूत्रम् इति चेत् अस्माकं शेषे इति तस्य विकारः एतावत्पर्यन्तम् अन्तर्भवति। एवं खलु। परन्तु नाम शेषे इत्यस्य अधिकारः तस्य विकारः एतावत्पर्यन्तं गच्छति। तस्य विकारः इति च तृतीयाध्यायस्य 34+100 सूत्रं भवति। तर्हि तत्र साधुः इत्यस्य नाम अयमधिकारः क्व यावत् इति चेत् तद्द्रष्टव्यं। तत्र साधुः इति तु सत्यं चतुर्थाध्यायस्य चतुर्थपादस्य 98 सूत्रं भवति। सत्यं शेषाधिकारेण अन्तर्भवति। परन्तु इदं तु यत् सूत्रं वर्तते किं कालात् साधु पुष्प्यत्पच्यमानेषु इति तु शेषाधिकारे एव अस्ति। यतः 34 सूत्रं यावत् शेषाधिकारः वर्तते अस्मिन् तृतीयपादे। कालात् साधु पुष्प्यत्पच्यमानेषु इति सूत्रं तु ततः पूर्वमेव वर्तते। एवं किल। अत इदं ततः पूर्वमेव वर्तते इति कृत्वा प्रकृते एतादृशः अर्थः वक्तुं शक्यते वर्षासु साधु वार्षिकं वासः इति। तत्र कथयति अस्य जाताद्यर्थेषु शैषिकेषु अन्तर्भावादिति भावः इति। अस्य नाम अस्य ठकः खलु। नाम
जाताद्यर्थेषु शैषिकेषु अन्तर्भावादिति भावः नाम तेषु अर्थेषु अस्य अन्तर्भावः वर्तते कस्य कालात् साधु पुष्प्युत्पद्यमानेषु इति साध्वर्थे कालवाचकात् शब्दात् तत्र यदुच्यमानं वर्तते तत्र तेषु एव अस्यापि अन्तर्भावः भवति नाम अस्य ठकः अपि अन्तर्भावः भवति एवं खलु अपि च तत्र कालात् साधु पुष्प्युत्पद्यमानेषु इति सूत्रं किं कथयति इति चेत् तदेव तेन तु अर्थविशेषः एव उच्यते अपि च यथा विहितं प्रत्ययाः भवन्ति इत्येव उच्यते एवं खलु तत्र इत्येव तस्य सूत्रार्थं पश्यन्तु तत्र इत्येव कालविशेषवाचिभ्यः सप्तमीसमर्थेभ्यः साध्वादिषु अर्थेषु यथा विहितं प्रत्ययो भवति इति उच्यते तर्हि यथा विहितं प्रत्ययः केन वर्षाभ्यष्टक् इत्यनेन इत्यर्थः समीचीनम् अर्थस्तु तत्र उच्यते कालात् साधु पुष्प्युत्पद्यमानेषु अतः अस्य वर्षासु साधु वार्षिकं वासः इति विग्रहः अपि युज्यते इति एवं खलु इति अयं विशेषः अर्थगतः अपि कश्चन विशेषः प्रकृते वर्तते अस्मिन् सूत्रे समीचीनम् अग्रिमं सूत्रम् अधुना पश्यामः अग्रिमं सूत्रं वर्तते सर्वत्राण् च तलोपश्च इति तत्र सर्वत्र इति अव्ययपदम् अस्ति अण् इति प्रथमान्तम् अस्ति च इति अव्ययपदं वर्तते तलोपः इति पुनः अव्यय इति प्रथमान्तं तलोपः इति प्रथमान्तं च इति अव्ययं सम्यक् तत्र तलोपः अत्र विग्रहः ज्ञेयः तस्य लोपः तलोपः तस्य नाम तकारस्य इत्यर्थः न तु तच्छब्दः तत्र तकारस्य लोपः तलोपः तत्र इदं सूत्रं कथितं सूत्रं वर्तते पुनः सत्यम् अष्टादशम् इतः प्राक्तनं सूत्रम् अस्माभिः पठितम् अष्टादशं सूत्रम् तत्र इदं सूत्रं तु तावत् वर्तते 22 सूत्रम् एवं किल अतः इतः पूर्वम् अन्यानि अपि कानिचन सूत्राणि पठ्यन्ते इति एवं खलु तत्र कानि सूत्राणि पठ्यन्ते इति चेत् छन्दसि ठञ् वसन्ताच्च हेमन्ताच्च इति तत्सूत्रत्रयम् एवं खलु नाम वर्षाभ्यष्टक् इति 18 सूत्रं 19 सूत्रं किं छन्दसि ठञ् ततः 20तमं वसन्ताच्च 21तमं हेमन्ताच्च तदनन्तरम् इदं सूत्रं 22तमं किं सर्वत्राण् च तलोपश्च इति सम्यक् अतः प्रकृते इतः पूर्वं यत् सूत्रं पठितं हेमन्ताच्च तस्मात् सूत्रात् प्रकृते हेमन्तात् इति पदस्य अनुवर्तनं भवति तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा शेषे इत्यादिकं तु अत्र अनुवर्तते एव समीचीनम् ततः अग्रे किं कथयति व्याख्याता तत् पश्यामः मूले आदौ सूत्रार्थः उक्तः वा सत्यं तदग्रे वक्ष्यते आदौ व्याख्याता किं कथयति तत् पश्यामः
छन्दसि इति अनुवृत्तिनिवृत्त्यर्थं सर्वत्र ग्रहणम् एवं खलु उक्तं खलु सूत्रं किं छन्दसि ठञ् तस्मात् छन्दसि इत्यस्य अनुवर्तनं न भवतु नाम केवलवेदे एव एषा व्यवस्था अधुना या अग्रे उच्यते सा केवलवेदार्थम् एव न उक्ता कदाचित् भवेत् एतदर्थं तत्र सर्वत्र इति ग्रहणं क्रियते सर्वत्र इति गृहीते तु लोके वा वेदे वा सर्वत्रापि इत्यर्थः ततः हेमन्ताच्च इति पूर्वसूत्रात् हेमन्तात् इत्यनुवर्तते तद् उक्तमेव अग्रे कथयति तदाह हेमन्तादित्यादिना सूत्रार्थं पश्यन्तु अधुना मूले हेमन्तात् अण स्यात् तलोपश्च वेदलोकयोः इति नाम हेमन्त इति शब्दात् अण इति प्रत्ययः भवति सम्यक् हेमन्त इति शब्दस्य त इत्यस्य च लोपः भवति क्व लोकवेदयोः अयं च अर्थः कुतः लभ्यते सर्वत्र इत्यनेन लभ्यते एवं खलु ततः चकारात् पक्षे ऋत्वण् इति नाम चकारः खलु पठितः सर्वत्राण् च इति तेन पक्षे ऋत्वण् अपि भवति तदेव व्याख्याता तत्र कञ्चन पक्षम् उपस्थापयति आदौ ननु सर्वत्राण् तलोपश्च इत्येव सिद्धे प्रथमचकारो व्यर्थः एवं खलु सर्वत्राण् च तलोपश्च इति चकारद्वयस्य का वा अपेक्षा सूत्रे सर्वत्राण् च इति एकः चकारः तलोपश्च इति अन्ते द्वितीयः चकारः कुतः तदेव व्याख्याता कथयति सर्वत्राण् तलोपश्च इति सूत्रिते एव अपेक्षितार्थलाभः भवति खलु अतः प्रथमचकारः कुतः इत्यतः किमाह चकारादिति मूले पश्यन्तु चकारात् पक्षे ऋत्वण् इति एवं खलु एकेन चकारेण तु हेमन्त इति शब्दः आनीतः अपरेण चकारेण तत्र अपरः पक्षः अपि निर्मितः नाम एकस्मिन् पक्षे तत्र एतेन विहितः यः अणः सः भविष्यति पक्षे ऋत्वण् भविष्यति उभयोः भेदः अयमेव एतेन सूत्रेण यः अण् क्रियते तस्मिन् अणि सति तलोपः अपि भविष्यति नाम एतेन नाम सर्वत्राण् च तलोपश्च इत्यनेन ऋत्वण् नाम सन्धिवेलादृतुनक्षत्रेभ्योऽण् इत्यनेन सूत्रेण च यः अण् विधास्यते सः अण् तस्मिन् अणि सति तु तलोपो न भविष्यति हेमन्त इति शब्दस्य सम्यक् इति तु सूत्रार्थः अधुना तावत् तत्र वयं इदं पठिष्यामः किमिति चेत् रूपाणि साधयामः प्रथमं रूपं वर्तते हैमनम् इति तर्हि कथं रूपसिद्धिः इति चेत् तद् हेमन्ते जातः अथवा हेमन्ते भवः इत्यादिषु अर्थेषु हेमन्त इति सप्तम्यन्तात् नाम हेमन्तञि इति सप्तम्यन्तात् पश्चात् तस्य सुपोधातुप्रातिपदिकयोः इत्यनेन लुक् खलु भवति अतः हेमन्तञि अण इत्यवस्थायां सर्वत्राण् च तलोपश्च इत्यनेन तकारस्य लोपः किम् अवशिष्यते हेमन् अ एवं खलु अणित्वात् आदिवृद्धिः हैमन् हैमन सु पूर्वरूपादिकं विधाय हैमनम् इति रूपं सिद्धं तर्हि हैमनम् इत्यस्य कोऽर्थः वसन्ते जातादिः हैमनं भवति समीचीनं ततः
पक्षे यत्र ऋत्वणं भवति तत्र तु हैमन्तम् इत्येव, तत्र तलोपः न भवति। तत्र हेमन्तशब्दात् अणिसति तत्र जाताद्दिषु शैषिकेषु अर्थेषु आदिवृद्धौ अलोपे सति हैमन्त सु पूर्वरूपादिकं विधाय हैमन्तम् इति भवति रूपं सिद्धम्। सम्यक्। ततः केचन विशेषाः अत्र सन्ति ये तत्र व्याख्यात्रा उच्यमानाः वर्तन्ते। तान् विशेषान् पश्यामः। यद्यपि रूपसिद्धिस्तु सम्पन्ना, किं कथयति इति चेत् हेमन्त इत्यत्र तकारात् प्राक् नकारस्य अनुस्वारपरसवर्णौ स्थितौ इति। तकारात् पूर्वं यः नकारः वर्तते किल, तस्य अनुस्वारः भवति, ततः परसवर्णत्वेन पुनः नकारः एव लभ्यते। नश्चापदान्तस्य झरि अनुस्वारस्य परसवर्णः इत्यादि पठितव्यवस्थया सन्धिप्रकरणे अस्माभिः सा व्यवस्था पठिता वर्तते। उच्यते तत्र तकाराकारसमुदायस्य लोपः इति पक्षे। नाम सर्वत्राण च तलोपश्च इतः वस्तुतः मुख्यः विचारः व्याख्यात्रा उपस्थाप्यमानः अस्ति। नाम तकाराकारसमुदायस्य लोपः इति पक्षे, नाम तकारस्य अकारस्य चापि लोपः भवति इति अस्मिन् पक्षे। नाम त इति नाम तकार अकार अनयोः द्वयोः अपि न केवलस्य व्यञ्जनभूतस्य एव तकारस्य लोपः, अपि तु तकार अकारयोः उभयोः अपि लोपः। नाम हेमन्त इत्यत्र तकार अकारः यः उक्तः वर्तते तस्य समुदायस्यपि लोपः इत्यस्मिन् पक्षे किम् अवशिष्यते? हेमन् अण् इति खलु अवशिष्यते। कथयति अनिति प्रकृतिभावान् नटिलोपः। नाम त इत्यस्य अकारसहितस्य लोपः जातः यदि, तर्हि किम् अवशिष्टं? हेमन् इति। एवं किल। तर्हि तत्र अन् यः वर्तते तस्य नस्तद्धिते इत्यनेन टिलोपः प्राप्तः भवति। अनान्तस्य भस्य टेर् लोपः स्यात् तद्धिते परे इति हि तस्य अर्थः। एवं खलु। तत्र उच्यते उक्तमेव, नाम उपायः उक्तः एव, अतः एव लोपः न भवति, अतः एव हैमन हैमन इत्येव भवति। तत् अग्रे उच्यते तकारस्य एव लोपः इति पक्षे तु, नाम यदि एवं कथयामः सर्वत्राण च तलोपश्च इत्यत्र तलोपः इत्यत्र तकारः व्यञ्जनरूप एव विवक्षितः, अकारस्तु तत्र उच्चारणार्थकः इति यदि उच्यते, तर्हि अस्मिन् पक्षे तु तर्हि केवलस्य व्यञ्जनस्य एव लोपः भविष्यति। एवं खलु। हेमन्त् क्षन्तव्यः हेमन् अण् व्यञ्जनभूतस्य एव लोपः अस्मिन् पक्षे विचारयन्तः स्मः वयं। कथयति अस्मिन् पक्षे तु अकारस्य यस्येति च इति लोपे, नाम यस्येति च इत्यनेन अकारस्य लोपः भवति। एवं खलु। तस्य आभिहीयत्वेन असिद्धत्वात् स्थानिवद्भावान् नटिलोपः, स्थानिवत्वाद्वा नटिलोपः इत्युच्यते। एवं खलु। यस्येति च इत्यनेन अकारस्य खलु लोपः क्रियते तस्य आभिहीयत्वेन। यद्यपि आभिहीयत्वविषयः अस्माभिः अग्रे पठिष्यते। असिद्धवदत्राभात् तिङन्तप्रकरणे ज्ञास्यते। एवं खलु। तत्र स्पष्टता भविष्यति। परन्तु प्रकृते तत्र आभिहीयत्वेन, नाम इदमेव अत्र चिन्तनीयम्। अहं नाम तत्सूत्रं विस्तरेण न व्याख्याय
अत्र वदामि यत् असिद्धवदत्राभात् इति पठिष्यमाणेन सूत्रेण तत्र टिलोपे कर्तव्ये अलोपः असिद्धः भवति। टिलोपः केन? नस्तद्धिते इत्यनेन। नैव नस्तद्धिते इत्यनेन। एवं खलु। अपि च अलोपः केन? यस्येति च इत्यनेन। एवं खलु। किं पुनः पङ्क्तिं पश्यामः। तकारस्य एव लोपः इति पक्षे तु अकारस्य यस्येति च इति लोपे तस्य आभियत्वेन असिद्धत्वात् स्थानिवत्वात् आमां स्थानिवत्वाद् वा नटिलोपः इति। सम्यक् सम्यक्। अकारः अस्ति खलु, तस्य यस्येति च इत्यनेन लोपः क्रियते, कृतः। तदनन्तरं तत्र टिलोपस्य प्राप्तिः जायते। एवं खलु। नाम यदि सः अकारः अपि लुप्तः तर्हि विद्यमानः यः टिभागः तस्य लोपस्य प्राप्तिः जायते। केन? नस्तद्धिते। एवं किल। तर्हि तत्र तस्य टिलोपस्य निवारणं पूर्वत्र तदेव असिद्धवदत्राभात् इत्यनेन सूत्रेण, नाम आभीये कर्तव्ये तदसिद्धं स्यात् इति तत्र उच्यते। नाम प्रकृते टिलोपे कर्तव्ये अलोपः असिद्धः स्यात्। नाम नस्तद्धिते लोपे इति इत्यस्य दृष्टौ यस्येति च इति इत्यनेन विहितः अलोपः असिद्धः। तथा चेत् अलोपः असिद्धश्चेत् तर्हि परतः तद्धितसंज्ञकः प्रत्ययः न लभ्यते, येन तद् नस्तद्धिते इत्यस्य प्रवृत्तिः स्यात्। अपि च इदं द्वयमपि सूत्रं किं? नस्तद्धिते इति यस्येति च इति द्वयमपि सूत्रम् आभीयाधिकारे भवति। आभीयञ्च किं तत्सर्वमपि तिङन्तप्रकरणे तत्र असिद्धवदत्राभात् इति सूत्रपठनसमये भविष्यति विषयः स्पष्टः। सद्यः सपादसप्ताध्याय्यामपि असिद्धत्वविचारः भवति इति विचारं भवन्तः बुद्धौ स्थापयन्तु। सपादसप्ताध्यायीं प्रति त्रिपादी असिद्धः सत्यं, परन्तु तादृशम् असिद्धत्वं सपादसप्ताध्याय्यामपि भवति। किं तत् स्थलम्? आभीयं स्थलं तत्। आभीयश्च क्व भवति इति चेत् तत् असिद्धवदत्राभात् इति सूत्रादारभ्य पादान्तं यावत् तत्र षष्ठाध्याये इति एतावान् भागः तत्र आभीयम् इत्युच्यते। एवं खलु। तस्मिन् कर्तव्ये तदसिद्धं स्यात्। नाम आभीये कार्ये कर्तव्ये तस्य असिद्धिः भवति इति असिद्धवदत्राभात् इति सूत्रपठनवेलायां विषयः स्पष्टः भवति। यदि तस्य सूत्रस्य कश्चन प्राक्संस्कारः भवतः अस्ति तर्हि तु अत्र अवगमनं भविष्यति, तर्हि क्लेशो नास्ति। एवं किल। अतः अपरम् उपायम् उक्तवान्। स्थानिवत्वाद्वा टिलोपः वा नटिलोपः इति। टिलोपः एव खलु वारणीयः, तस्य उपायः उच्यमानः वर्तते। नाम केन? तर्हि स्थानिवद्भावः अचः परस्मिन् पूर्वविधौ इत्यनेन स्थानिवद्भावेन तत्र अकारः पुनः उपस्थितः भवति, अतः टिलोपो न भवति इति पक्षः कदा? यदि तकारस्य केवलस्य व्यञ्जनभूतस्य लोपः इत्युच्यते तदा। एवं खलु। यदि तु समग्रस्य अपि तकारस्य लोपः उच्यते तदा तु नस्तद्धिते इत्यस्ति एव किल। क्षन्तव्यः, अन् इत्यस्ति एव किल। तेन नस्तद्धिते इत्यस्य बाधः क्रियते, प्रकृतिभावः एव विधीयते, अतः अन् तथैव तिष्ठति इति। अतः हैमनम् इत्येव रूपम्। हेमन्ते भवम् अथवा हेमन्ते जातं हैमनम् इत्युच्यते। ततः अग्रिमं रूपं तत्र हैमन्तं। सर्वत्राणचतलोपश्च इत्यस्य प्रवृत्त्या हैमनं नाम एतेन विहितेन अण् प्रत्यये सति तत्र
तलोपे च सति हैमनम् इति रूपं सिद्धं भवति। पक्षे तु हैमन्तम् इति भवति, नाम ऋत्वण ऋत्वणः पक्षे तु हैमन्तम् इति रूपं सिद्धं भवति। एवं खलु। तर्हि तत्र उच्यते ऋत्वणिरूपम् इति। अतः तदेव सन्धिवेलाद् ऋतुनक्षत्रेभ्यो इति इत्यनेन ऋत्वणि नाम ऋत्वण यः उक्तः सः अण अत्र वर्तते। तत्र उच्यते अत्र न तलोपः, नाम अस्मिन् अणि सति तकारस्य लोपो न भवति इति। कुतः न भवति तदुच्यते। तत्र कारणं सः कथयति किं, तस्य एतत् सूत्रप्रतिपदोक्ताण सन्नियोगशिष्टत्वादिति भावः इति। नाम लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति परिभाषां पुरस्कृत्य समाधानं वदन्नस्ति एषः। एवं किल। तत्र सत्यं तत्त्वबोधिनिकारेणापि उक्तं, किं पश्यन्तु, हैमन्तमिति ऋत्वणि तकारलोपो न भवति, तस्य सर्वत्राण च तलोपश्चेति प्रतिपदोक्तेन अण सन्नियोगशिष्टत्वात्। एतच्च प्रत्याख्यातं भाष्ये, नाम इदं सूत्रं भाष्ये प्रत्याख्यातं वर्तते। बहु तु नाम आं तर्हि बालमनोरमायाः पङ्क्तिं पश्यन्तु। अत्र न तलोपः तस्य एतत् सूत्रप्रतिपदोक्त अणासन्नियोगशिष्टत्वादिति भावः। नाम सर्वत्राणचतुरोपश्च इत्यनेन यः अण उक्तः सः प्रतिपदोक्तः वर्तते। लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम्, अर्थात् तलोपस्य विधानार्थं प्रतिपदोक्तः अण एव ग्राह्यः इति तत्त्वबोधिनिकारस्य अपि च बालमनोरमाकारस्य आशयः। नाम सर्वत्राणचतलोपश्च इत्यनेन यः अण विधीयते सन्नियोगशिष्टस्य, अर्थात् तेन तस्य अणः योगे यः तस्य अणः योगे सत्येव, अथवा तेन अणायोगे सत्येव तत्र तलोपः विधातव्यः। यः तु ऋत्वण, अर्थात् सन्धिवेलाद् ऋतुनक्षत्रेभ्योऽण् इत्यनेन यः अण उक्तः सः तस्य अणः योगे तु तत्र तलोपोऽपि न भवति। अतः एव विकल्पेन रूपद्वयम् उच्यते। तत्र किञ्चित् तदेव लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणमिति न्यायस्य आश्रयः अत्र गृहीतः वर्तते इति। आम्, सर्वत्राणचतलोपश्च इत्यनेन विहितस्य अणः प्रतिपदोक्तत्वं सिन्धुवेलाद् इत्यस्य लाक्षणिकत्वं तलोपे कर्तव्ये, न तु अन्यथा इति तु अत्र सूक्ष्मतया विचारणीयं। भवतु न। अस्तु, अत्र यदि कस्य प्रतिपदोक्तत्वं कस्य लाक्षणिकत्वम् इति स्फुटं नावगम्यते तर्हि एतावत्तु बुद्धौ स्थापयितुमेव शक्यते। सर्वत्राणचतलोपश्च इत्यनेन यः अणकृतः तस्मिन् पक्षे एव तलोपः, सिन्धुवेलाद् इत्यनेन यः लोपः इत्यनेन यः अण विधीयते तस्मिन् अणि सति तत्र तलोपोऽपि न, तलोपः न इति। समीचीनम् इति कश्चन विशेषः अत्र उक्तः। भाष्यादिषु तु इदं प्रत्याख्यातमिति तत्त्वबोधिनिकारः वदति। तत्सद्यः मूलेनोक्तं न चात्र उक्तम्, अतः अस्माभिरपि विस्तरेण न चर्च्यते। विस्तरार्थं तु उद्ग्रन्थ एव द्रष्टव्यः इति एतावान् विशेषः एतत् सूत्रगतः भवति। ततः अग्रिमं सूत्रम् अत्र उच्यते। तच्च एवं सायं चिरन् प्राह्णे प्रगे व्यवेभ्यश्च्युतिलौ तुट्च। प्रकृते सायं चिरं प्राह्णे प्रगे व्ययेभ्यः इति पञ्चमी विभक्तिः भवति, बहुवचनं च भवति इति एकं पदं। ट्युट्युलौ इति प्रथमाविभक्तेः द्विवचनान्तं, तुट् इति प्रथमान्तं, च इति अव्ययपदम्
पदद्वयस्य विग्रहः ज्ञेयः। सायञ्जनं प्राह्णे प्रगेव्ययेभ्यः इत्यस्य ट्युटिलौ इत्यस्य च। तत्र प्रथमस्य एवं विग्रहः सायञ्च चिरञ्च प्राह्णे च प्रगे च अव्ययञ्च सायञ्चिरं प्राह्णे प्रगेव्ययानि तेभ्यः सायञ्चिरं प्राह्णे प्रगेव्ययेभ्यः। एवम् अत्र इतरेतरयोगद्वन्द्वसमासः अवगन्तव्यः। एवं खलु। ततः ट्युश्च ट्युल्च ट्युट्युलौ अत्रापि इतरेतरयोगद्वन्द्वः एव वर्तते। समीचीनम्। ततः अग्रे किं किम् अनुवर्तते तदपि खलु द्रष्टव्यं। व्याख्याता किं कथयन्नस्ति तदपि पश्यामः। सायञ्जिरम् अस्तु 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 चतुर्भेति अस्तु, सः सूत्रार्थं प्रविष्टवान् साक्षात्। भवतु, वयं पश्यामः। तत्र कालाठञ् इत्यतः तत्र वचनविपरिणामं विधाय कालेभ्यः इति अनुवर्तते, इति अनुवर्तयामः। ततः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वाशेषे इति इमानि पदानि अपि अनुवर्तन्ते। सम्यक्। ततः सूत्रार्थं प्रति आगन्तव्यम्। सायमित्यादि चतुर्भ्यः तत्र व्याख्याता कथयति सायञ्चिरं प्राह्णे प्रगे इत्येभ्यः इत्येतेभ्यः अथवा इति एभ्यः। पुनः मूलं प्रति गच्छन्तु सूत्रार्थं प्रति। सायम् इत्यादिभ्यः चतुर्भ्यः अव्ययेभ्यश्च। अव्ययानि च कानि भवन्ति वयं जानीमः। कालवाचिभ्यः, ते कालवाचकाः भवेयुः। ट्युट्युलौ स्तः, ट्यु अपि च ट्युल्। कालवाचिभ्यः इत्यत्र व्याख्याता कथयति कालाठ्ठिङ् इत्यतस्तदनुवृत्तेरिति भावः। ततः अस्य अनुवर्तनं भवति अतः। सम्यक्। तयोस्तुट् च इति किम् उक्तं? ट्युट्युलौ स्तः तयोः तुट्। तयोः कयोः तत्र व्याख्याता कथयति ट्युट्युलोः इत्यर्थः। तयोः तुडागमः, तुट् च टित् भवति, वयं जानीमः। टित्वात् यस्य उक्तः तस्य आद्यावयवः तस्य तुटः भवति। तुटश्च त् इति व्यञ्जनं केवलम् अवशिष्टं भवति। टकारस्य इति संज्ञा भवति, उकारः तत्र उच्चारणार्थकः भवति। समीचीनम्। तत्र अग्रे व्याख्याता कथयति ननु सायन्तनमित्यादौ कथं योरनादेशः। रूपाणि अग्रे साधयिष्यन्ते। सायम् इति मकारान्तः शब्दः, ततः ट्युप् प्रत्ययः अथवा ट्युल् प्रत्ययः, उभयोः अपि यु खलु अवशिष्यते। सायं यु। सम्यक्। तत्र तस्य तुडागमः तत्र कथयति कथं योः अनादेशः। यः यु वर्तते तस्य स्थाने युवोरणाकौ इत्यनेन सूत्रेण कथं वा अनादेशः कर्तुं शक्यते, कुतः, का आपत्तिः, तदग्रे कथयति। युवोरणाकौ इति अङ्गाधिकारस्थम्, अङ्गाधिकारे विहितं किं युवोरणाकौ। ततः कथयति अङ्गात् परयोः यु वु इत्येतयोः अनाकौ विधीयेते इति तेन सूत्रेण उच्यते। नाम अङ्गात् परतः एव इमौ अपेक्षितौ कौ, यु इति अपि च वु इति एतौ
प्रत्ययविशेषौ। एवं खलु। प्रकृते च कथयति, प्रकृते च अन्तरङ्गत्वात् तुटि यु इत्यस्य, नाम अन्तरङ्गत्वात् आदौ तुडेव अत्र प्रवर्तते इति। नाम अनादेशात् प्राक् तुटः अन्तरङ्गत्वात् अनादेशात् पूर्वं तुडेव प्रवर्तेत इति, अथवा प्रवर्तते इति कथयति। प्रकृते च अन्तरङ्गत्वात् तुटि यु इत्यस्य, नाम तुडागमः यदि पूर्वमेव जातः तर्हि का स्थितिः? नाम अनादेशात् पूर्वमेव यदि तुडागमः जातः तर्हि का स्थितिः? सायं यु सायं त यु इति स्थितिः जाता। सायं त यु कथयति, तुटि यु इत्यस्य अङ्गात् परत्वाभावात्, नाम इदानीं यः यु वर्तते सः अङ्गात् परतः न लभ्यते। अङ्गं किं वर्तते? सायम् इति। यस्मात् प्रत्ययः विहितः वर्तते तदादेस्तदङ्गं, यस्मात् प्रत्ययविधिस्तदा नैव नैव किं यस्मात् प्रत्ययविधिस्तद् सूत्रमेव विस्मर्यते भो। यस्मात् प्रत्ययविधिस्तदङ्गं कथं? यस्मात् प्रत्ययविधिस्तदादिप्रत्ययेऽङ्गम् इति अस्ति सूत्रं, प्रसिद्धं, वयं जानीमः। मम किञ्चित् परिभाषायाः अपि मिश्रणं जायमानम् आसीत्, अतः सूत्रे किञ्चित् भ्रान्तः भवतु। सूत्रोच्चारणे भ्रान्तः, सूत्रं तु परिचितं भवतु नाम। तर्हि उच्यते यु इत्यस्य अङ्गात् परत्वाभावात् अनादेशो न सम्भवति। एवं खलु। अङ्गात् परतः तु कः वर्तते? तुट्, यस्य त इति अवशिष्टः, त इति व्यञ्जनम् अवशिष्टं वर्तते। एवं खलु। नाम यु इति न लभ्यते, त इति लभ्यते, तर्हि तस्य अनादेशः न स्यात् खलु। युवोरनाकौ, यतः युवोरनाकौ अङ्गात् परतः विद्यमानस्य योः अथवा वोः अनादेशम् अकादेशं वा करोति, अकादेशं च करोति। एवं खलु। ततः अग्रे कथयति, न च तदागमास्तद्ग्रहणेन गृह्यन्ते इति न्यायः अस्ति खलु। यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते, आगमाः यस्य विहिताः वर्तन्ते तद्ग्रहणेनैव गृह्यन्ते। तर्हि तुट् सहितः यु यु एव इति अपि न वक्तव्यं। तदेव कथयति, न च तदागमास्तद्ग्रहणेन गृह्यन्ते इति न्यायेन त्यु इत्यस्यापि युग्रहणेन, आगमसहितः सः यु एव, तर्हि त्यु इत्यपि यु इत्येवमेव तत्र गृहीष्यते। इत्यस्यापि युग्रहणेन ग्रहणात् तस्याङ्गात् परत्वं निर्बाधम् इति वाच्यं। नाम त्यु इति तुडागमः कृतश्चेदपि यदागमपरिभाषया त्यु यु अनयोः भेदो नास्ति, त्यु इति यु एव अस्ति। अतः अङ्गात् परत्वम् अस्य योः स्थितिः अस्ति एव। अङ्गात् परत्वं निर्बाधं वर्तते, कापि बाधः नास्ति। आगमः आगत्य बाधान् न जनयति, यतः आगमः मित्रवद् भवति इति न वाच्यं। तत्र कथयति अग्रे, निर्दिश्यमानस्य आदेशाः भवन्ति चरायाः जरसन्यत्रस्याम् इत्यत्रापि एषा परिभाषा पठिता आसीत्, भवन्तः स्मरेयुः। कथयति, निर्दिश्यमानस्य आदेशाः भवन्ति इति परिभाषया योः एव अनादेशप्राप्तेः, नाम यु इत्यस्य एव अनादेशः भवति, तस्य च तुटा व्यवहितत्वात्। पुनः नाम भवतु, नाम यदागमपरिभाषा अपि अस्ति, परन्तु तत्र निर्दिश्यमानस्य आदेशः भवन्ति इत्यपि खलु अस्ति एव। नाम यः निर्दिष्टः वर्तते सूत्रे तस्य एव आदेशः, स च यु न तु त्यु। भवतु नाम यदागमपरिभाषा, परन्तु अन्यापि परिभाषा वर्तते। निर्दिश्यमानश्च कः? यु, न तु त्यु। सूत्रे यु इत्यस्य अनादेशः क्रियते, न तु त्योः अनादेशः क्रियते। अतः निर्दिश्यमानस्य आदेशः भवति इत्यस्याः परिभाषायाः प्रवृत्त्या
कथयति तस्य तस्य नाम योः च तुटाव्यवहितत्वात् नाम तुटा तत्र व्यवधानं मध्ये क्रियते इति कृत्वा अङ्गात् परत्वाभावात् नाम अङ्गात् परत्वं तस्य नास्ति इत्यर्थः। इत्यत आह किमाह तुटः प्राक् अनादेशः इति। तत्र मूले समाधानम् उक्तं तुटः प्रागनादेशः एषः। भोः तुडागमः अनन्तरं तुडागमः भवतु नाम अन्तरङ्गः अथवा तस्य अन्तरङ्गत्वं भवतु नाम तथापि तस्य पूर्वं प्रवृत्तिः न कुतः अनद्यतने तदेव कथयति कुत इत्यत आह नाम तुटः प्रागेव अनादेशः कुतः इत्यत आह किमाह अनद्यतने इत्यादि निर्देशात् इति। अनद्यतने लुङ् अनद्यतने लङ् इति उच्यते खलु। अतः तत्र प्रयोगः कृतः वर्तते। तादृशान् प्रयोगान् दृष्ट्वा वयं जानीमः यत् प्रकृते तुडागमात् पूर्वमेव अनादेशः जातः वर्तते इति। एवं खलु अनद्यतने लङ् अनद्यतने लुट् इति तत्र सूत्रद्वयं वर्तते। अन्यत्रापि अनद्यतनशब्दस्य प्रयोगः कृतः भवेदेव। अतः अस्मिन् सूत्रे अनद्यतन इति शब्दे यः अद्यतनशब्दः अन्तः समासे प्रयुक्तः णञ् समासे प्रयुक्तः तत्र अद्य इति अव्ययात् युप् प्रत्ययः विहितः तस्य अनादेशः कृतः ततः तस्य तुडागमः कृतः वर्तते। अतः तन्निर्देशं ज्ञापयित्वा वयं कथयामः यत् प्रकृते आदौ अनादेशः पश्चात् तुडागमः इति। एवं खलु उक्तं खलु इत्यादि निर्देशात् आदि इति तत्र उक्तं तर्हि आदिना किं ग्राह्यं तत्र उच्यते आदिना घकालतनेषु कालनाम्नः इति एकं सूत्रं पूर्वं पठितं किल। आदिना घकालतनेषु इत्यत्र तेनेति ग्राह्य इत्यत्र तनेति ग्राह्यं तेन इति न तनेति ग्राह्यं नाम घकालतनेषु कालनाम्नः इत्यस्मिन् सूत्रे तन इति गृहीतं खलु तत् किम् तदेव तादृशः अन इति तत्र पठितः वर्तते योः स्थाने यः आदेशभूतः यस्य तुडागमः वर्तते इति। अतः अयमपि निर्देशः अत्र प्रमाणं भवति। कस्मिन् किन्निमित्तं प्रमाणं भवति यथा तद् किन्निमित्तं प्रमाणं भवति इति चेत् तुटः प्रागेव अनादेशः भवति अनादेशात् परं प्रकृते तुड् भवति इत्यर्थः। समीचीनम् इति कश्चन विशेषः सैद्धान्तिकः तत्रोदाह्रियते सायन्तनमिति मम व्याख्यायां यकारस्य उपरि अनुस्वारो नास्ति तत्र अनुस्वारः योज्यताम् यथा सायन्तनम् इति साधनीयमस्ति मूले अनुस्वारः सम्यक् अस्ति। तत्र कथयति किं शो अन्तःकर्मणि अन्तःकर्मणि इति वा अन्तःकर्मणि प्रायः शो अन्तःकर्मणि इति धातोः घञ् नाम घञ् प्रत्यये सति सायशब्दः दिवावसाने रूढः इति नाम दिवसस्य अवसानं नाम सन्धिकालः सायङ्कालिकः यः भवति खलु तन्निमित्तं सायशब्दः रूढः वर्तते। शो धातुः धात्वादेशः सः इत्यनेन षकारस्य सकारो भवति शो घञ् घञः अवशिष्यते अवादेशः भवति धातोः शव् सव् ञत्वात् तत्र उपधावृद्धिः अपि भवति खलु साव रूपं तु किं साधनीयं शो अन्तःकर्मणि इति अस्ति खलु इति धातोः घञ् घञ् प्रत्ययः सति सायशब्दः कथं सिद्ध्यति
शो अन्तःकर्मणि इति धातोः घञ् प्रत्ययः यदि कृतः तर्हि तु घञः अ खलु अवशिष्यते। सो इति ओ इति अस्ति यदि तस्य औ इति वृद्धिः स्यात्, औ इत्यस्य स्थाने तु आवादेशः स्यात्। तस्य वकारस्य यकारः कुतः आगतः? अस्तु, एतत् सर्वमपि अग्रिमपाठे चिन्तयिष्यामः। अद्यतनपाठे तावत् इदमेव। सायन्तनम् इत्यतः आरभ्य अग्रे पुनः द्रक्ष्यामः। भवतु नाम मङ्गलं। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च अस्माकं क्रमे तद्धितेषु शैशिकप्रकरणस्य अस्य 15 पाठः सम्पन्नतां गतः।